अथ 40 सर्गः। अथ रामश्च सीता च लक्ष्मणश्च कृताञ्जलिः उपसङ्गृह्य राजानम् चक्रुर्दीनाः प्रदक्षिणम् तम् चापि समनुज्ञाप्य धर्मज्ञः सह सीतया राघवः शोकसम्मूढो जननीमभ्यवादयत् अन्वक्षम् लक्ष्मणो भ्रातुः कौसल्यामभ्यवादयत् अपि मातुः सुमित्राया जग्राह चरणौ पुनः तम् वन्दमानम् रुदती माता सौमित्रिमब्रवीत् हितकामा महाबाहुम् मूर्ध्युपाघ्राय लक्ष्मणम् सृष्टस्त्वम् वनवासाय स्वनुरक्तः सुहृज्जने रामे प्रमादम् मा कार्षीः पुत्रभ्रातरि गच्छति व्यसनीवासमृद्धो वा गतिरेष तवानघा एष लोके सताम् धर्मो यज्ञेष्ठवशगो भवेत् इदम् हि वृत्तमुचितम् कुलस्यास्य सनातनम् दानम् दीक्षा च यज्ञेषु तनुत्यागो मृधेषु हि लक्ष्मणम् त्वेव मुक्त्वासौ संसिद्धम् प्रिय राघवम् सुमित्रा गच्छ गच्छेति पुनः पुनरुवाच तम् रामम् दशरथम् विद्धि माम् विद्धि जनकात्मजाम् अयोध्यामटवीम् विद्धि गच्छतात यथा सुखम् ततः सुमन्त्रः काकुत्स्थम् प्राञ्जलिर्वाक्यमब्रवीत् विनीतो विनयज्ञश्च मातलिर्वासवम् यथा रथमारोह भद्रम् ते राजपुत्रमहायशः क्षिप्रम् त्वाम् प्रापयिष्यामि यत्र माम् राम वक्ष्यसे 14 हि वर्षाणि वस्तव्यानि वने त्वया तान्यपक्रमितव्यानि यानि देव्या प्रचोदितः तम् रथम् सूर्यसङ्काशम् सीता हृष्टेन चेतसा आरुरोहवरारोह कृत्वालङ्कारमात्मनः वनवासम् हि सङ्ख्याय वासांस्याभरणानि च भर्तारमनुगच्छन्त्यै सीतायै श्वशुरो ददौ तथैवायुधजातानि भ्रातृभ्याम् कवचानि च रथोपस्थे प्रविन्यस्य सचर्म कठिनम् च यत् अथोज्ज्वलनसङ्काशम् चामीकरविभूषितम् तमारुरुहतुस्तूर्णम् भ्रातरौ रामलक्ष्मणौ सीता तृतीयानारूढान् दृष्ट्वा रथमचोदयत् सुमन्त्रः सम्मतानश्वान् वायुवेगसमाञ्जवे प्रयाते तु महारण्यम् चिररात्राय राघवे बभूव नगरे मूर्च्छा बलमूर्च्छा जनस्य च तत्समाकुलसम्भ्रान्तम् मत्तसङ्कुपितद्विपम् हयसिञ्जितनिर्घोषम् पुरमासीन्महास्वनम् ततः स बालवृद्धा सा पुरी परमपीडिता राममेवाभिदुद्रावघर्मार्तः सलिलम् यथा पार्श्वतः पृष्ठतश्चापि लम्बमानास्तदुन्मुखाः बाष्पपूर्णमुखाः सर्वे तमूचुर्भृशनिस्वनाः संयच्छ वाजिनाम् रश्मीन् सूतयाहि शनैः शनैः मुखम् द्रक्ष्याम रामस्य दुर्दर्शम् नो भविष्यति आयसंहृदयम् नूनम् राममातुरसंशयम् यद्देवगर्भप्रतिमे वनम् याति न भिद्यते कृतकृत्या हि वैदेही छायेवानुगतापतिम् न जहातिरता धर्मे मेरुमर्कप्रभा यथा अहो लक्ष्मणसिद्धार्थः सततम् प्रियवादिनम् भ्रातरम् देवसङ्काशम् यस्त्वम् परिचरिष्यसि महत्येषा हि ते बुद्धिरेष चाभ्युदयो महान् एष स्वर्गस्य मार्गश्च यदेनमनुगच्छसि एवम् वदन्तस्ते सोढुम् न शेकुर्बाष्पमागतम् नरास्तमनुगच्छन्ति प्रियमिक्ष्वाकुनन्दनम् अथ राजावृतस्त्रीभिर्दीनाभिर्दीनचेतनः निर्जगामप्रियम् पुत्रम् द्रक्ष्यामीति ब्रुवन् गृहात् शुश्रुवे चाग्रतस्त्रीणाम् रुदतीनाम् महास्वनः यथा नादः करेणूनाम् बद्धे महति कुञ्जरे पिता हि राजा काकुत्स्थः श्रीमान् सन्नस्तदा बभौ परिपूर्णः शशीकाले ग्रहेणोपप्लुतो यथा
स च श्रीमानचिन्त्यात्मा रामो दशरथात्मजः सूतम् सञ्चोदयामास त्वरितम् बाह्यतामिति रामो याहीति तम् सूतम् तिष्ठेति च जनस्तथा उभयम् नाशगत्सूतः कर्तुमध्वनिचोदितः निर्गच्छति महाबाहौ रामे पौरजनाश्रुभिः पतितैरभ्यवहितम् प्रणनाशमहीरजः रुदिताश्रुपरिद्यूनम् हाहाकृतमचेतनम् प्रयाणे राघवस्यासीत् पुरम् परमपीडितम् शुश्रावनयनैः स्त्रीणामस्रमायास सम्भवम् मीनसङ्क्षोभचलितैः सलिलम् पङ्कजैरिव दृष्ट्वा तु नृपतिः श्रीमानेकचित्तगतम् पुरम् निपपातैव दुःखेन कृत्तमूल इव द्रुमः ततो हलहला शब्दो जज्ञे रामस्य पृष्ठतः नराणाम् प्रेक्ष्य राजानम् सीदन्तम् भृशदुःखितम् हा रामेति जनाः केचिद्राममातेति चापरे अन्तःपुरसमृद्धम् च क्रोशन्तम् पर्यदेवयन् अन्वीक्षमाणो रामस्तु विषण्णम् भ्रान्तचेतसम् राजानम् मातरम् चैव ददर्शानुगतौ पथि सबद्ध इव पाशेन किशोरो मातरम् यथा धर्मपाशेन संयुक्तः प्रकाशम् नाभ्युदैक्षत पदातिनौ च यानार्हा वदुःखार्हौ सुखोचितौ दृष्ट्वा सञ्चोदयामास शीघ्रम् याहीति सारथिम् न हि तत्पुरुषव्याघ्रो दुःखजम् दर्शनम् पितुः मातुश्च सहितम् शक्तस्तोत्रैर्नुन्न इव द्विपः प्रत्यगारमिवायान्ति सवत्सावत्सकारणात् बद्धवत्सा यथा धेनु राममाताभ्यधावत तथा रुदन्तीम् कौसल्याम् रथम् तमनुधावतीम् क्रोशन्तीम् राम रामेति हासीते लक्ष्मणेन च रामलक्ष्मणसीतार्थम् स्रवन्तीम् वारिनेत्रजम् असकृत्प्रैक्षत सताम् नृत्यन्तीमिव मातरम् तिष्ठेति राजा चुक्रोश याहि याहीति राघवः सुमन्त्रस्य बभूवात्मा चक्रयोरिव चान्तरा नाश्रौषमिति राजानमुपालब्धोऽपि वक्ष्यसि चिरम् दुःखस्य पापिष्ठमिति रामस्तमब्रवीत् स रामस्य वचः कुर्वन्ननुज्ञाप्य च तम् जनम् व्रजतोऽपि हयाञ्शीघ्रम् चोदयामास सारथिः न्यवर्तत जनो राज्ञो रामम् कृत्वा प्रदक्षिणम् मनसाप्याशु वेगेन नन्यवर्तत मानुषम् यमिच्छेत् पुनरायातम् नैनम् दूरमनुव्रजेत् इत्यमात्या महाराजमूचुर्दशरथम् वचः तेषाम् वचः सर्वगुणोपपन्नः प्रस्विन्नगात्रः प्रविषण्णरूपः निशम्य राजा कृपणः स भार्यो व्यवस्थितस्तम् सुतमीक्षमाणः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 40 सर्गः।